ಮನೆಯೇ ಮೊದಲ ಪಾಠಶಾಲೆ, ಜನನಿ ತಾನೇ ಮೊದಲ ಗುರುವು, ಜನನಿಯಿಂದ ಪಾಠ ಕಲಿತ ಜನರೇ ಧನ್ಯರು. ಪ್ರತಿಯೊಬ್ಬ ವಿದ್ಯಾರ್ಥಿಗೂ ಕೂಡ ಅವರ ಮೊದಲನೇ ಗುರು ತಾಯಿಯಾಗಿರ್ತಾರೆ. ಆದರೆ ಅಧಿಕೃತವಾಗಿ ಶಾಲೆಗೆ ಬಂದಾಗ ಅವರ ವಿದ್ಯಾಭ್ಯಾಸ ಪ್ರಾರಂಭವಾಗುತ್ತೆ. ಅಂತ ಇವತ್ತು ನಮ್ಮ ಶಾಲೆನಲ್ಲಿ ನಮ್ಮ ಪುಟಾಣಿ ಮಕ್ಕಳಿಗೆ ನಾವು ಅಕ್ಷರಾಭ್ಯಾಸ ಕಾರ್ಯಕ್ರಮವನ್ನ ಇಟ್ಕೊಂಡಿದೀವಿ. ಬನ್ನಿ, ಅಕ್ಷರಾಭ್ಯಾಸ ಕಾರ್ಯಕ್ರಮ ಯಾವ ರೀತಿ ನಡೆಯುತ್ತೆ, ಹಾಗೆ ನಮ್ಮ ಪುಟಾಣಿ ಮಕ್ಕಳು ಹಾಗೆ ಅವ್ರ ಪೋಷಕರು ಈ ಒಂದು ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಯಾವ ರೀತಿ ಪಾಲ್ಗೊಳ್ತಾರೆ ಅಂತ ನೋಡೋಣ. ಈಗಾಗಲೇ ಎಲ್ಲರೂ ಕೂಡ ಸಾಂಸ್ಕೃತಿಕ ಉಡುಗೆನಲ್ಲಿ ಈ ದಿನದ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಬಂದಿದ್ದಾರೆ. ಬನ್ನಿ, ಅಕ್ಷರಾಭ್ಯಾಸ ಕಾರ್ಯಕ್ರಮವನ್ನು ಪ್ರಾರಂಭಿಸೋಣ. तव भानुमान अनिमे रात्रौ प्रदाक्षेय विघ्नकृतो यावत् सर्वसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपमहालक्ष्मी नमः। मङ्गलदीपप्रज्वलनमुहूर्तः शुभमुहूर्तोऽस्त्यनुवृन्दन्तो शुभमुहूर्तोऽस्तु। माया ते गृहे वाजिते ते शृङ्गे विलिख्ये स्वाहा। ॐ कर्तवेन प्रजाभूता सहितं। नमः। हरि ओं। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। गुरुवे सर्वलोकानां विशते सर्व विजये नोविना विजये सर्वविद्यानां दक्षिणामूर्तये नमः। वागर्ताव संपृक्तौ वागर्तप्रतिपत्तये जगतौ पितरौ वन्दे पार्वती परमेश्वरौ शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाषकृतौ वन्दे भगवन्तः पुनः पुनः। भारती कर्णापात्रं भारती पदभूषणं भारती परमारूढं भारतीतीतमाश्रये विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विदुशेखरभारतीं। सद्गुरुचरणारविन्दाभ्यां नमः। ॐ आगमार्थं देवानां गमनार्थं रक्षता कुर्याद्घण्टारमन्तत्रा देवतापानवाद्यम् इति मन्त्रेण घण्टानादं कृत्वा अवसर्पन्तु ये भूता पुंसंसिताः ये भूता विद्यकर्तारः तेन शन्तु शुभाज्ञया। अपक्रामतु भूताद्या सर्वे ते भूमिवारकाः। सर्वेषां विरोधेन पूजा कर्मसमारभे। पृथ्वी त्वया धृता लोका दैवी त्वं विष्णुनाथा त्वञ्च धारय मां देवी पवित्रं पुरुषासनं। विष्णुशक्तिसमत्पन्ने स्वर्णवर्णमहीतले अनेकरत्नसम्भूते भूमिदेवी नमोऽस्तुते। आसनादिभूषिद्धिं कृत्वा मङ्गलकर क्रोधिनाम संवत्सरस्य उत्तरायणे ग्रीष्म ऋतौ ज्येष्ठमासे शुक्लपक्षे अद्यां नवम्यां शुभतिथौ वासरः वासरस्तु एवं इति मन्दवासरसंयुक्तायां शुभवारा शुभयोगा शुभकर्ण एवं ಗುಣ ಸಕಲ ವಿಶೇಷಣ ವಿಶಿಷ್ಟಾಯಾಂ ಶುಭತಿಥೌ. ಎಲ್ಲರೂ ಮಮ ಅಂತ ಅನ್ಕೊಳ್ಳಿ. ಮಮ ಉಪಾರ್ಥ ಸಮಸ್ತ ದುರಿತಕ್ಷಯ ದ್ವಾರ ಶ್ರೀ ಪರಮೇಶ್ವರ ಪರಮೇಶ್ವರಿ ಪ್ರೀತ್ಯರ್ಥಂ ಅಸ್ಮಾಕಂ ಅಂತ ಹೇಳ್ಕೊಳ್ಳಿ. ಸಕುಟುಂಬಾನಾಂ ಕ್ಷೇಮ ಸ್ಥೈರ್ಯ ಧೈರ್ಯ ವಿಜಯ ಅಭಯ ಆಯು ಆರೋಗ್ಯ ಅಷ್ಟೈಶ್ವರ್ಯಾಭಿವೃದ್ಧ್ಯರ್ಥಂ ವಿಶೇಷೇಣ ಸಮಸ್ತ ಮಂಗಳಾವ್ಯಾಪ್ತ್ಯರ್ಥಂ ಯಜಮಾನಸ್ಯ ನಿಮ್ಮ ಮಂದೇವ್ರನ್ನ ಒಂದ್ಸಲ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೊಳ್ಳಿ. ಯಜಮಾನಸ್ಯ ಇಷ್ಟದೇವತಾ ಕುಲದೇವತಾ ಲಕ್ಷ್ಮೀ ವೆಂಕಟ ಯಾವ ದೇವರು ಇರುತ್ತೋ ಅದನ್ನ ಲಕ್ಷ್ಮೀ ವೆಂಕಟೇಶ್ವರ ಸ್ವಾಮಿ ದೇವತಾ ಪೂರ್ಣ ಅನುಗ್ರಹ ಪ್ರಸಾದ ಸಿದ್ಧತೆ. ಹೇಳಿ. ಮಮ ಗಂಡು ಮಕ್ಕಳಾದ್ರೆ ಕುಮಾರ ಕುಮಾರ ಕುಮಾರಸ್ಯ ಅಂತ ಹೇಳ್ಕೊಳ್ಳಿ. ಹೆಣ್ಮಕ್ಳಾದ್ರೆ ಕುಮಾರ್ಯ. ನಿಮ್ಮ ಹೆಸರುಗಳು ಗೋತ್ರಗಳು ಹೇಳ್ಕೊಂಬಿಡಿ. ಆಮೇಲಿಂದ್ರ ಮಮ ಕುಮಾರಸ್ಯ ಮಮ ಕುಮಾರ್ಯ. ಹೇಳಿ. ಮಮ ಕುಮಾರಸ್ಯ ಕುಮಾರ್ಯ ಸದ್ವಿದ್ಯಾ ಸೂತ್ರ ಅಧ್ಯಯನ ಯೋಗ್ಯತಾ ಸಿದ್ಧ್ಯರ್ಥಂ ಅಕ್ಷರ ಅಭ್ಯಾಸ ಕರ್ಮ ಕರಿಷ್ಯೆ. ಆದೌ ನಿರ್ವಿಘ್ನೇನ ಉತ್ತರೋತ್ತರ ಅಭಿವೃದ್ಧ್ಯರ್ಥಂ ಮಹಾಗಣಪತಿ ಪ್ರಾರ್ಥನಾ ಪೂರ್ವಕ ಸರಸ್ವತಿ ದೇವತಾ ಮಹಾಲಕ್ಷ್ಮಿ ದೇವತಾ ಪೂಜಾಖ್ಯಂ ಆಚಾರ್ಯಮುಖೇನ ಕರಿಷ್ಯೆ ಇತಿ ಸಂಕಲ್ಪ್ಯ. ಆ ಹೂವನ್ನ ಆ ಸ್ಲೇಟ್ ಮೇಲೆ ಹಾಕ್ಬಿಡಿ. प्रसङ्गत्वेन कलशाराधनं करिष्ये। कलशं गन्धाक्षरपत्रपुष्पैरभ्यश्च हस्तेनाचार्यनाममष्टवत्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदमानशृण्वन्नोतिभिस्सैदसादं सिद्धिबुद्धिसमेत श्रीमन्महागणपतिदेवताभ्यो नमः। ध्यायामि, ध्यानं समर्पयामि। ಹಾಕ್ಬಿಡಿ, ಸ್ಲೇಟ್ ಮೇಲೆ ಹಾಕಿ। ಮತ್ತೆ ಮತ್ತೆ ಹೂವು ಹೂವು ಇಟ್ಕೊಳ್ಳಿ। ಓಂ ಪ್ರಣೋ ದೇವಿ ಸರಸ್ವತಿ ವಾಜೇವಾಜಿನೇವತಿ ನಾಮ ವಿತ್ರಿಯವತು ವಾಗ್ದೇವ್ಯೈ ನಮಃ। ಇಮಾಂ ಸಂಗೃಹ್ಣಾಮಿ ద్వాదశారత్నీరచనా భవతి। ద్వాదశమాసా సంవత్సరः సంవత్సరమేవావరుంధే మౌంజీ భవతి। ఊర్ధ్వైముంజాः ఊర్జమేవావరుంధే। చిత్రా నక్షత్రం భవతి। చిత్రం వా। ಲಕ್ಷ್ಮಿ.